श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपवश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्यन्नुतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवौतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात इषु शिवतमा शिवं बभूवते धनुः। शिवा शरव्या यातवतया नो रुद्रमृडय। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे। शिवां गिरितां कुरु माहि गुंसि पुरुषं जगत। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यता नः सर्वमिज्जगदयक्षगुंसुमुना असत। अद्य वोचदभिवक्ता प्रथमो देव्योऽभिषक। अहिगुश्च सर्वाञ्जम्भयत् सर्वाश्च यातु धान्यः। असो यास्तम्रो अरुण उत बभ्रूसु मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुषिताः सहस्तशो वैशागुं हेड ईमहे। असयो वसस्पतिनीलग्रीवो विलोहित। उतेनं गोपा अदशन्नदशन्न दुहार्यः। उतेनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अथो ये अस्य सत्वानो हम तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयोरात्नियोजाम्। याश्च ते हस्तैषवपराता भगवो वप। अवतत्य धनुस्वगुं सहस्राक्षशते शुधे। निशीर्य शल्यानां मुखा शिवो न सुमना भव। विज्यं धनुकपर्दिनो विशल्यो बाणवागुम् उत। अनेशन्नस्ते शव आभुरस्य निषङ्गतिः। याते हेतिडमीडुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वस्तम् अक्षम्या परिभुजः। नमस्ते अश्वायुधायानातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुधिस्तवारे अस्मिन् निदेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय श्रीनीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमो सस्पिञ्जराय त्विषिमते पथीनां पतये नमो। नमो बब्लुषाय व्याधिनेन्नानां पतये नमो। नमो हरिकेशायो पवीतिने पुष्टाणां पतये नमो। नमो भवस्य हेत्ये जगतां पतये नमो। नमः रुद्राय तथा विने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहिताय स्थपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कसायोषधीनां पतये नमो। नमो उच्चैर्घोषाय कृन्दयते पत्तीनां पतये नमो। नमो कृत्स्नवीताय धावते सत्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमो ककुभाय निषङ्गिणे स्तेनानां पतये नमो। नमो निषङ्गिणे इषुधिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो। नमो निचेरवे परिचरारण्यानां पतये नमो। नमः सुकाभिभ्यो दिदागुंसभ्यो मश्नतां पतये नमो। नमो सिमद्भ्यो नक्तचन्द्रभ्यः प्रकन्तानां पतये नमो। नमः उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमो। नमो इषुमद्भ्यो
धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विशदभ्यश्च वो नमो नमः सदभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपदभ्यो जागृतभ्यश्च वो नमो नमस्तिष्ठभ्यो दावदभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्तगुंहतिभ्यश्च वो नमो नमः ग्रस्सेभ्यो ग्रस्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महभ्यः शुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमो रथेभ्यो रथेपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः श्रुतभ्यः संग्रहीतभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शुकभ्यो धन्वकभ्यश्च वो नमो नमः मृग्युभ्यः शनिभ्यश्च वो नमो नमः शभ्यः शपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तचेशाय च नमः सहस्ताक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीरुष्टमाय च सुमते च नमो हस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रियाय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्रियाय च शिभ्याय च नमो ऊर्म्याय च वसन्याय च नमः सोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो यम्याय च शिम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावबिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तिष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः शुद्ध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कुप्याय चावट्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेध्याय च विद्युत्ताय च नमः ईघ्रियाय चातप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कुल्याय च नमः पार्याय चावर्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय चालाध्याय च नमः शष्पाय च भेन्याय च नमः सिकत्याय च प्रवायाय च नमः इरण्याय च प्रपथ्याय च नमः किंगुंशिलाय च शयनाय च नमः कपर्दिने च पुलस्तये च नमो कोष्ठाय च गहयाय च नमस्तल्प्याय च गहेयाय च नमः कट्याय च गरिष्ठाय च नमो हद्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च नमो उर्वर्याय च सूर्म्याय च नमः पर्णाय च पर्णशदाय च नमो पगुरमाणाय चाभिद्यते च नमः आखिद्यते च प्रखिद्यते च नमो वकिरिकेभ्यो देवानागुंहद्येभ्यो नमो विषिणवत्केभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः गापेयन्दसस्पते दरिद्रनीललोहित येषां पुरुषाणामेषां पशूनामावेमारोमो येषां किञ्चनाममत या ते रुद्रशिवा तनुः शिवा विश्वाह भेषजी शिवा रुद्र
रुद्रस्य भेषजी तया नो मृडजीवसे यमागुं रुद्राय तवसे कपर्दिने शयद्दीराय प्रभरामहे मतिं यथा नश्यं सद्दिपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं मृडानो रुद्रोतनो मयस्कृति शयद्दीराय नमसा विधेमते यश्चं च योश्च मनुरायजे पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमानो अर्वकं मानो क्षन्तमुतमानो उक्षितं मानो वधि पीतरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनिये मान आयुषि मानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रवामितो वदि हविष्मन्तो नमसा विधेमते आराक्ते गोन उत पूरुषग्ने शयद्दीराय सुमनस्मे ते अस्तु रक्षाचनो अधीचदेव बृहताचन शर्म यच्छद्दिब्राहाः स्तुहि श्रुतं गर्तसदं युवानमुग्नं भीममुत्हत्नमुग्नं मृडाचरित्ते रुद्रस्तवानो अनयन्ते अस्मिन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिवर्णक्तु परितेशस्य दतिर्मतिरधायोः अवस्थिरामद्बद्धस्तनुष्वमीडवस्तु कायतनयाय उडय मीडुस्तम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधनिधाय कत्तिं वसान आचरपिनाकं बिभ्रदागहि विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयो नमस्य निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराची नामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्त्वण्णवेऽन्तरिक्षे भवाधि नीलग्रीवाः शितिकण्ठाः शर्वा अधशमाचराः नीलग्रीवाः शितिकण्ठा दिवगुं रुद्रा उपस्थिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशितासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विभूतो जनान् ये पथां प्रतिरक्षय लव्रदायुवयुधः ये तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंस्तश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वशमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशस्तेभ्यो नमस्तेनो मृडयन्तु ते यं दिष्टो यश्च नो देष्टितं भोजम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रोऽग्नो यो अप्सयोषदिषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टुहि यशुषुधन्वायो विश्वशचैति भेषजस्य यश्वामहेशो मनसाय रुद्रं नमो भिदेव सुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यं शिवाभिमर्शनः येते सहस्रमयुतं पाशा मृत्यो मृत्याय हन्तवे तान् यज्ञसमायया सर्वानवह यजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां गन्तिरसि रुद्रो मा विशान्ततः तेनानेनाप्यायस्वः नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्तिः शान्तिः शान्तिः।